ॐ श्री गणेशाय नमः। अथ श्री बगलामुखी अष्टोत्तरशतनाम स्तोत्रम्। ॐ ब्रह्मास्त्ररूपिणी देवी माता श्री बगलामुखी चिक्चिक्थिर्ज्ञानरूपा च ब्रह्मानन्दप्रदायिनी महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी भुवनेशी जगन्माता पार्वती सर्वमंगला ललिता भैरवी शान्ता अन्नपूर्णा कुलेश्वरी वाराही छिन्नमस्ता च तारा काली सरस्वती जगत्पूज्या महामाया कामेशी भगमालिनी दक्षपुत्री शिवांकस्था शिवरूपा शिवप्रिया सर्वसंपत्करी देवी सर्वलोकवशंकरी वेद विद्या महापूज्या भक्ताद्वेषी भयंकरी स्तंभरूपा स्तंभिनी च दुष्टस्तंभनकारिणी भक्तप्रिया महाभोगा श्री विद्या ललितांबिका मैना पुत्री शिवानंदा मातंगी भुवनेश्वरी नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा नागिनी नागपुत्री च नगराजसुता उमा पीतांबरा पीतपुष्पा च पीतवस्त्रप्रिया शुभा पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा अर्धचंद्रधरी देवी गदामुद्गरधारिणी सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया रुद्ररूपा रुद्रशक्ति दिन्मयी भक्तवत्सला लोकमाता शिवा संध्या शिवपूजन तत्परा धनाध्यक्षा धनेशी च धर्मदा धनदाधना चंडदर्पहरी देवी शुंभासुरनिवर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी मधुकैटभहन्त्री च रक्तबीजविनाशिनी धूम्राक्षिदैत्यहन्त्री च भण्डासुरविनाशिनी रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका ज्वालामुखी भद्रकाली वगला शत्रुनाशिनी इंद्राणी इंद्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी जिह्वा मुद्गरधारिणी भक्तानन्दकरी देवी वगला परमेश्वरी अष्टोत्तरशतं नाम्नां वगलायास्तु यः पठेत् रिपुबाधा विनिर्मुक्तः लक्ष्मीस्थैर्यमुवाप्नुयात् भूतप्रेतपिशाचाश्च ग्रहपीडानिवारणं राजानो वशमायाति सर्वैश्वर्यं च विन्दति नानाविद्यां च लभते राज्यं प्राप्नोति निश्चितं भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्। ॐ ब्रह्मास्त्ररूपिणी देवी माता श्री बगलामुखी चिक्चिक्थिर्ज्ञानरूपा च ब्रह्मानन्दप्रदायिनी महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी भुवनेशी जगन्माता पार्वती सर्वमंगला ललिता भैरवी शान्ता अन्नपूर्णा कुलेश्वरी वाराही छिन्नमस्ता च तारा काली सरस्वती जगत्पूज्या महामाया कामेशी भगमालिनी दक्षपुत्री शिवांकस्था शिवरूपा शिवप्रिया सर्वसंपत्करी देवी सर्वलोकवशंकरी वेद विद्या महापूज्या भक्ताद्वेषी भयंकरी स्तंभरूपा स्तंभिनी च दुष्टस्तंभनकारिणी भक्तप्रिया महाभोगा श्री विद्या ललितांबिका मैना पुत्री शिवानंदा मातंगी भुवनेश्वरी नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा। नागिनी नागपुत्री च नगराजसुता उमा पीताम्बरा पीतपुष्पा च पीतवस्त्रप्रिया शुभा पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा अर्धचन्द्रधरी देवी गदामुद्गरधारिणी सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया रुद्ररूपा रुद्रशक्ति दिन्मयी भक्तवत्सला लोकमाता शिवा संध्या शिवपूजन तत्परा धनाध्यक्षा धनेशी च धर्मदा धनदाधना चण्डदर्पहरी देवी शुम्भासुरनिवर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी मधुकैटभहन्त्री च रक्तबीजविनाशिनी धूम्राक्षदैत्यहन्त्री च भण्डासुरविनाशिनी रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका ज्वालामुखी भद्रकाली वगला शत्रुनाशिनी इन्द्राणी इन्द्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी जिह्वा मुद्गरधारिणी भक्तानन्दकरी देवी वगला परमेश्वरी अष्टोत्तरशतं नाम्नां वगलायास्तु यः पठेत् रिपुबाधा विनिर्मुक्तः लक्ष्मीस्थैर्यमुवाप्नुयात् भूतप्रेतपिशाचाश्च ग्रहपीडानिवारणं राजानो वशमायाति सर्वैश्वर्यं च विन्दति नानाविद्यां च लभते राज्यं प्राप्नोति निश्चितं भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्। ॐ ब्रह्मास्त्ररूपिणी देवी माता श्रीवगलामुखी चिच्चित्थिर्ज्ञानरूपा च ब्रह्मानन्दप्रदायिनी महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी भुवनेशी जगन्माता पार्वती सर्वमङ्गला ललिता भैरवी शान्ता अन्नपूर्णा कुलेश्वरी वाराही छिन्नमस्ता च तारा काली सरस्वती जगत्पूज्या महामाया कामेशी भगमालिनी दक्षपुत्री शिवाङ्कस्था शिवरूपा शिवप्रिया सर्वसम्पत्करी देवी सर्वलोकवशङ्करी वेदविद्या महापूज्या भक्ताद्वेषी भयङ्करी स्तम्भरूपा स्तम्भिनी च दुष्टस्तम्भनकारिणी भक्तप्रिया महाभोगा श्रीविद्या ललिताम्बिका मैनापुत्री शिवानन्दा मातङ्गी भुवनेश्वरी नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा नागिनी नागपुत्री च नगराजसुता उमा पीताम्बरा पीतपुष्पा च पीतवस्त्रप्रिया शुभा पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा अर्धचन्द्रधरी देवी गदामुद्गरधारिणी सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया रुद्ररूपा रुद्रशक्ति दिन्मयी भक्तवत्सला लोकमाता शिवा संध्या शिवपूजन तत्परा धनाध्यक्षा धनेशी च धर्मदा धनदाधना चण्डदर्पहरी देवी शुम्भासुरनिवर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी मधुकैटभहन्त्री च रक्तबीजविनाशिनी धूम्राक्षदैत्यहन्त्री च भण्डासुरविनाशिनी रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका ज्वालामुखी भद्रकाली वगला शत्रुनाशिनी इन्द्राणी इन्द्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी। जिह्वा मुद्गरधारिणी भक्तानन्दकरी देवी वगला परमेश्वरी। अष्टोत्तरशतं नाम्नां वगलायास्तु यः पठेत् रिपुबाधा विनिर्मुक्तः लक्ष्मीस्थैर्यमुवाप्नुयात्। भूतप्रेतपिशाचाश्च ग्रहपीडानिवारणं राजानो वशमायाति सर्वैश्वर्यं च विन्दति। नानाविद्यां च लभते राज्यं प्राप्नोति निश्चितं भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्। ॐ ब्रह्मास्त्ररूपिणी देवी माता श्रीवगलामुखी चिक्चिक्थिर्ज्ञानरूपा च ब्रह्मानन्दप्रदायिनी महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी भुवनेशी जगन्माता पार्वती सर्वमङ्गला ललिता भैरवी शान्ता अन्नपूर्णा कुलेश्वरी वाराही छिन्नमस्ता च तारा काली सरस्वती जगत्पूज्या महामाया कामेशी भगमालिनी दक्षपुत्री शिवाङ्कस्था शिवरूपा शिवप्रिया सर्वसम्पत्करी देवी सर्वलोकवशङ्करी वेदविद्या महापूज्या भक्ताद्वेषी भयङ्करी स्तम्भरूपा स्तम्भिनी च दुष्टस्तम्भनकारिणी भक्तप्रिया महाभोगा श्रीविद्या ललिताम्बिका मैनापुत्री शिवानन्दा मातङ्गी भुवनेश्वरी नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा नागिनी नागपुत्री च नगराजसुता उमा पीताम्बरा पीतपुष्पा च पीतवस्त्रप्रिया शुभा पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा अर्धचन्द्रधरी देवी गदामुद्गरधारिणी सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया रुद्ररूपा रुद्रशक्ति दिन्मयी भक्तवत्सला लोकमाता शिवा सन्ध्या शिवपूजन तत्परा धनाध्यक्षा धनेशी च धर्मदा धनदाधना चण्डदर्पहरी देवी शुम्भासुरनिवर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी मधुकैटभहन्त्री च रक्तबीजविनाशिनी धूम्राक्षदैत्यहन्त्री च भण्डासुरविनाशिनी रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका ज्वालामुखी भद्रकाली वगला शत्रुनाशिनी इन्द्राणी इन्द्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी जिह्वा मुद्गरधारिणी भक्तानन्दकरी देवी वगला परमेश्वरी। अष्टोत्तरशतं नाम्नां वगलायास्तु यः पठेत् रिपुबाधा विनिर्मुक्तः लक्ष्मीस्थैर्यमुवाप्नुयात्। भूतप्रेतपिशाचाश्च ग्रहपीडानिवारणं राजानो वशमायाति सर्वैश्वर्यं च विन्दति। नानाविद्यां च लभते राज्यं प्राप्नोति निश्चितं भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्। ॐ ब्रह्मास्त्ररूपिणी देवी माता श्रीवगलामुखी चिक्चिक्थिर्ज्ञानरूपा च ब्रह्मानन्दप्रदायिनी महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी भुवनेशी जगन्माता पार्वती सर्वमङ्गला ललिता भैरवी शान्ता अन्नपूर्णा कुलेश्वरी वाराही छिन्नमस्ता च तारा काली सरस्वती जगत्पूज्या महामाया कामेशी भगमालिनी दक्षपुत्री शिवाङ्कस्था शिवरूपा शिवप्रिया सर्वसम्पत्करी देवी। सर्वलोकवशङ्करी वेदविद्या महापूज्या भक्ताद्वेषी भयङ्करी स्तम्भरूपा स्तम्भनी च दुष्टस्तम्भनकारिणी भक्तप्रिया महाभोगा श्रीविद्या ललिताम्बिका मैनापुत्री शिवानन्दा मातङ्गी भुवनेश्वरी नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा नागिनी नागपुत्री च नगराजसुता उमा पीताम्बरा पीतपुष्पा च पीतवस्त्रप्रिया शुभा पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा अर्धचन्द्रधरी देवी गदामुद्गरधारिणी सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया रुद्ररूपा रुद्रशक्ति दिन्मयी भक्तवत्सला लोकमाता शिवा संध्या शिवपूजन तत्परा धनाध्यक्षा धनेशी च धर्मदा धनदाधना चण्डदर्पहरी देवी शुम्भासुरनिवर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी मधुकैटभहन्त्री च रक्तबीजविनाशिनी धूम्राक्षदैत्यहन्त्री च भण्डासुरविनाशिनी रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका ज्वालामुखी भद्रकाली वगला शत्रुनाशिनी इन्द्राणी इन्द्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी जिह्वा मुद्गरधारिणी भक्तानन्दकरी देवी वगला परमेश्वरी अष्टोत्तरशतं नाम्नां वगलायास्तु यः पठेत् रिपुबाधा विनिर्मुक्तः लक्ष्मीस्थैर्यमुवाप्नुयात् भूतप्रेतपिशाचाश्च ग्रहपीडानिवारणं राजानो वशमायाति सर्वैश्वर्यं च विन्दति नानाविद्यां च लभते राज्यं प्राप्नोति निश्चितं भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्। ॐ ब्रह्मास्त्ररूपिणी देवी माता श्रीवगलामुखी चिक्चिक्थिर्ज्ञानरूपा च ब्रह्मानन्दप्रदायिनी महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी भुवनेशी जगन्माता पार्वती सर्वमङ्गला ललिता भैरवी शान्ता अन्नपूर्णा कुलेश्वरी वाराही छिन्नमस्ता च तारा काली सरस्वती जगत्पूज्या महामाया कामेशी भगमालिनी दक्षपुत्री शिवाङ्कस्था शिवरूपा शिवप्रिया सर्वसम्पत्करी देवी सर्वलोकवशङ्करी वेदविद्या महापूज्या भक्ताद्वेषी भयङ्करी स्तम्भरूपा स्तम्भिनी च दुष्टस्तम्भनकारिणी भक्तप्रिया महाभोगा श्रीविद्या ललिताम्बिका मैनापुत्री शिवानन्दा मातङ्गी भुवनेश्वरी नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा नागिनी नागपुत्री च नगराजसुता उमा पीताम्बरा पीतपुष्पा च पीतवस्त्रप्रिया शुभा पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा अर्धचन्द्रधरी देवी गदामुद्गरधारिणी सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया रुद्ररूपा रुद्रशक्ति दिन्मयी भक्तवत्सला लोकमाता शिवा संध्या शिवपूजन तत्परा धनाध्यक्षा धनेशी च धर्मदा धनदाधना चण्डदर्पहरी देवी शुम्भासुरनिवर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी मधुकैटभहन्त्री च रक्तबीजविनाशिनी। धूम्राक्षिदैत्यहन्त्री च भण्डासुरविनाशिनी रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका ज्वालामुखी भद्रकाली वगला शत्रुनाशिनी इन्द्राणी इन्द्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी जिह्वा मुद्गरधारिणी भक्तानन्दकरी देवी वगला परमेश्वरी। अष्टोत्तरशतं नाम्नां वगलायास्तु यः पठेत् रिपुबाधाविनिर्मुक्तः लक्ष्मीस्थैर्यमुवाप्नुयात्। भूतप्रेतपिशाचाश्च ग्रहपीडानिवारणं राजानो वशमायाति सर्वैश्वर्यं च विन्दति नानाविद्यां च लभते राज्यं प्राप्नोति निश्चितं भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्। ॐ ब्रह्मास्त्ररूपिणी देवी माता श्रीवगलामुखी चिक्चिक्थिर्ज्ञानरूपा च ब्रह्मानन्दप्रदायिनी महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी भुवनेशी जगन्माता पार्वती सर्वमङ्गला ललिता भैरवी शान्ता अन्नपूर्णा कुलेश्वरी वाराही छिन्नमस्ता च तारा काली सरस्वती जगत्पूज्या महामाया कामेशी भगमालिनी दक्षपुत्री शिवाङ्कस्था शिवरूपा शिवप्रिया सर्वसम्पत्करी देवी सर्वलोकवशङ्करी वेदविद्या महापूज्या भक्ताद्वेषी भयङ्करी स्तम्भरूपा स्तम्भिनी च दुष्टस्तम्भनकारिणी भक्तप्रिया महाभोगा श्रीविद्या ललिताम्बिका मैनापुत्री शिवानन्दा मातङ्गी भुवनेश्वरी नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा नागिनी नागपुत्री च नगराजसुता उमा पीताम्बरा पीतपुष्पा च पीतवस्त्रप्रिया शुभा पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा अर्धचन्द्रधरी देवी गदामुद्गरधारिणी सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया रुद्ररूपा रुद्रशक्ति दिन्मयी भक्तवत्सला लोकमाता शिवा संध्या शिवपूजन तत्परा धनाध्यक्षा धनेशी च धर्मदा धनदाधना चण्डदर्पहरी देवी शुम्भासुरनिवर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी मधुकैटभहन्त्री च रक्तबीजविनाशिनी धूम्राक्षिदैत्यहन्त्री च भण्डासुरविनाशिनी रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका ज्वालामुखी भद्रकाली वगला शत्रुनाशिनी इन्द्राणी इन्द्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी जिह्वा मुद्गरधारिणी भक्तानन्दकरी देवी वगला परमेश्वरी। अष्टोत्तरशतं नाम्नां वगलायास्तु यः पठेत् रिपुबाधाविनिर्मुक्तः लक्ष्मीस्थैर्यमुवाप्नुयात्। भूतप्रेतपिशाचाश्च ग्रहपीडानिवारणं राजानो वशमायाति सर्वैश्वर्यं च विन्दति नानाविद्यां च लभते राज्यं प्राप्नोति निश्चितं भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्। ॐ ब्रह्मास्त्ररूपिणी देवी माता श्रीवगलामुखी चिक्चिक्थिर्ज्ञानरूपा च ब्रह्मानन्दप्रदायिनी महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी भुवनेशी जगन्माता पार्वती सर्वमङ्गला ललिता भैरवी शान्ता अन्नपूर्णा कुलेश्वरी वाराही छिन्नमस्ता च तारा काली सरस्वती जगत्पूज्या महामाया कामेशी भगमालिनी दक्षपुत्री शिवांकस्था शिवरूपा शिवप्रिया सर्वसंपत्करी देवी सर्वलोकवशंकरी वेद विद्या महापूज्या भक्ताद्वेषी भयंकरी स्तंभ रूपा स्तंभनी च दुष्ट स्तंभनकारिणी भक्तप्रिया महाभोगा श्री विद्या ललितांबिका मैना पुत्री शिवानंदा मातंगी भुवनेश्वरी नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा नागिनी नागपुत्री च नगराजसुता उमा पीतांबरा पीतपुष्पा च पीतवस्त्रप्रिया शुभा पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा अर्धचंद्रधरी देवी गदामुद्गरधारिणी सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया रुद्ररूपा रुद्रशक्ति दिन्मयी भक्तवत्सला लोकमाता शिवा संध्या शिवपूजन तत्परा धनाध्यक्षा धनेशी च धर्मदा धनदाधना चंडदर्पहरी देवी शुंभासुरनिवर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी मधुकैटभहन्त्री च रक्तबीजविनाशिनी धूम्राक्षदैत्यहन्त्री च भण्डासुरविनाशिनी रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका ज्वालामुखी भद्रकाली वगला शत्रुनाशिनी इंद्राणी इंद्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी जिह्वा मुद्गरधारिणी भक्तानंदकरी देवी वगला परमेश्वरी अष्टोत्तरशतं नाम्नां वगलायास्तु यः पठेत् रिपुबाधा विनिर्मुक्तः लक्ष्मीस्थैर्यमुवाप्नुयात् भूतप्रेतपिशाचाश्च ग्रहपीडानिवारणं राजानो वशमायाति सर्वैश्वर्यं च विन्दति नानाविद्यां च लभते राज्यं प्राप्नोति निश्चितं भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्। ॐ ब्रह्मास्त्ररूपिणी देवी माता श्रीवगलामुखी चिच्चिक्थिर्ज्ञानरूपा च ब्रह्मानन्दप्रदायिनी महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी भुवनेशी जगन्माता पार्वती सर्वमंगला ललिता भैरवी शांता अन्नपूर्णा कुलेश्वरी वाराही छिन्नमस्ता च तारा काली सरस्वती जगत्पूज्या महामाया कामेशी भगमालिनी दक्षपुत्री शिवांकस्था शिवरूपा शिवप्रिया सर्वसंपत्करी देवी सर्वलोकवशंकरी वेद विद्या महापूज्या भक्ताद्वेषी भयंकरी स्तंभ रूपा स्तंभनी च दुष्ट स्तंभनकारिणी भक्तप्रिया महाभोगा श्री विद्या ललितांबिका मैना पुत्री शिवानंदा मातंगी भुवनेश्वरी नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा नागिनी नागपुत्री च नगराजसुता उमा पीतांबरा पीतपुष्पा च पीतवस्त्रप्रिया शुभा पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा अर्धचंद्रधरी देवी गदामुद्गरधारिणी सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया रुद्ररूपा रुद्रशक्ति दिन्मयी भक्तवत्सला लोकमाता शिवा संध्या शिवपूजन तत्परा धनाध्यक्षा धनेशी च धर्मदा धनदाधना चण्डदर्पहरी देवी शुम्भासुरनिवर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी मधुकैटभहन्त्री च रक्तबीजविनाशिनी धूम्राक्षदैत्यहन्त्री च भण्डासुरविनाशिनी रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका ज्वालामुखी भद्रकाली वगला शत्रुनाशिनी इन्द्राणी इन्द्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी जिह्वा मुद्गरधारिणी भक्तानन्दकरी देवी वगला परमेश्वरी अष्टोत्तरशतं नाम्नां वगलायास्तु यः पठेत् रिपुबाधा विनिर्मुक्तः लक्ष्मीस्थैर्यमुवाप्नुयात् भूतप्रेतपिशाचाश्च ग्रहपीडानिवारणं राजानो वशमायाति सर्वैश्वर्यं च विन्दति नानाविद्यां च लभते राज्यं प्राप्नोति निश्चितं भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्। ॐ ब्रह्मास्त्ररूपिणी देवी माता श्रीवगलामुखी चिक्चिक्थिर्ज्ञानरूपा च ब्रह्मानन्दप्रदायिनी महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी भुवनेशी जगन्माता पार्वती सर्वमङ्गला ललिता भैरवी शान्ता अन्नपूर्णा कुलेश्वरी वाराही छिन्नमस्ता च तारा काली सरस्वती जगत्पूज्या महामाया कामेशी भगमालिनी दक्षपुत्री शिवाङ्कस्था शिवरूपा शिवप्रिया सर्वसम्पत्करी देवी सर्वलोकवशङ्करी वेदविद्या महापूज्या भक्ताद्वेषी भयङ्करी स्तम्भरूपा स्तम्भिनी च दुष्टस्तम्भनकारिणी भक्तप्रिया महाभोगा श्रीविद्या ललिताम्बिका मैनापुत्री शिवानन्दा मातङ्गी भुवनेश्वरी नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा नागिनी नागपुत्री च नगराजसुता उमा पीताम्बरा पीतपुष्पा च पीतवस्त्रप्रिया शुभा पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा अर्धचन्द्रधरी देवी गदामुद्गरधारिणी सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया रुद्ररूपा रुद्रशक्ति दिन्मयी भक्तवत्सला लोकमाता शिवा सन्ध्या शिवपूजन तत्परा धनाध्यक्षा धनेशी च धर्मदा धनदाधना चण्डदर्पहरी देवी शुम्भासुरनिवर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी मधुकैटभहन्त्री च रक्तबीजविनाशिनी धूम्राक्षदैत्यहन्त्री च भण्डासुरविनाशिनी रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका ज्वालामुखी भद्रकाली वगला शत्रुनाशिनी इन्द्राणी इन्द्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी जिह्वा मुद्गरधारिणी भक्तानन्दकरी देवी वगला परमेश्वरी अष्टोत्तरशतं नाम्नां वगलायास्तु यः पठेत् रिपुबाधा विनिर्मुक्तः लक्ष्मीस्थैर्यमुवाप्नुयात् भूतप्रेतपिशाचाश्च ग्रहपीडानिवारणं राजानो वशमायाति सर्वैश्वर्यं च विन्दति नानाविद्यां च लभते राज्यं प्राप्नोति निश्चितं भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्। ॐ ब्रह्मास्त्ररूपिणी देवी माता श्रीवगलामुखी चिक्चिक्थिर्ज्ञानरूपा च। ब्रह्मानन्दप्रदायिनी महाविद्या महालक्ष्मी श्रीमत्त्रिपुरसुन्दरी भुवनेशी जगन्माता पार्वती सर्वमंगला ललिता भैरवी शांता अन्नपूर्णा कुलेश्वरी वाराही छिन्नमस्ता च तारा काली सरस्वती जगत्पूज्या महामाया कामेशी भगमालिनी दक्षपुत्री शिवांकस्था शिवरूपा शिवप्रिया सर्वसंपत्करी देवी सर्वलोकवशंकरी वेद विद्या महापूज्या भक्ताद्वेषी भयंकरी स्तंभ रूपा स्तंभनी च दुष्ट स्तंभनकारिणी भक्तप्रिया महाभोगा श्री विद्या ललितांबिका मैना पुत्री शिवानंदा मातंगी भुवनेश्वरी नारसिंही नरेन्द्रा च नृपाराध्या नरोत्तमा नागिनी नागपुत्री च नगराजसुता उमा पीतांबरा पीतपुष्पा च पीतवस्त्रप्रिया शुभा पीतगन्धप्रिया रामा पीतरत्नार्चिता शिवा अर्धचंद्रधरी देवी गदामुद्गरधारिणी सावित्री त्रिपदा शुद्धा सद्यो रागविवर्धिनी विष्णुरूपा जगन्मोहा ब्रह्मरूपा हरिप्रिया रुद्ररूपा रुद्रशक्ति दिन्मयी भक्तवत्सला लोकमाता शिवा संध्या शिवपूजन तत्परा धनाध्यक्षा धनेशी च धर्मदा धनदाधना चंडदर्पहरी देवी शुंभासुरनिवर्हिणी राजराजेश्वरी देवी महिषासुरमर्दिनी मधुकैटभहन्त्री च रक्तबीजविनाशिनी धूम्राक्षदैत्यहन्त्री च भण्डासुरविनाशिनी रेणुपुत्री महामाया भ्रामरी भ्रमराम्बिका ज्वालामुखी भद्रकाली वगला शत्रुनाशिनी इंद्राणी इंद्रपूज्या च गुहमाता गुणेश्वरी वज्रपाशधरा देवी जिह्वा मुद्गरधारिणी भक्तानन्दकरी देवी वगला परमेश्वरी अष्टोत्तरशतं नाम्नां वगलायास्तु यः पठेत् रिपुबाधा विनिर्मुक्तः लक्ष्मीस्थैर्यमुवाप्नुयात् भूतप्रेतपिशाचाश्च ग्रहपीडानिवारणं राजानो वशमायाति सर्वैश्वर्यं च विन्दति नानाविद्यां च लभते राज्यं प्राप्नोति निश्चितं भुक्तिमुक्तिमवाप्नोति साक्षात् शिवसमो भवेत्।